शुक्लां विष्णुं विजयवन्नं चतुर्भुजं प्रसन्नं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। क्रियः कुरूणामधिपस्य पालनीं प्रजासुवृत्तिं यमयं तवेदितुं सवर्णिलिङ्गी विदितः समाजयौ युधिष्ठिरं द्वैतवने द्विषङ्कमानो भवतः पराभवम्। विशङ्कमानो भवतः पराभवम् विशङ्कमानो भवतः पराभवम् नृपासनस्थोऽपि वनाधिवासिनः नृपासनस्थोऽपि वनाधिवासिनः नृपासनस्थोऽपि वनाधिवासिनः दुरोदरच्छद्मजितां समीहते। दुरोदरच्छद्मजितां समीहते दुरोदरच्छद्मजितां समीहते न येन जेतुं जगतीं सुयोधनः। न येन जेतुं जगतीं सुयोधनः न येन जेतुं जगतीं सुयोधनः विशङ्कमानः भवतः पराभवम् नृपासनः अधः अपि नृपासनस्थः नृपासनतः अपि वनाधिवासिनः दुरोदर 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 और ये शब्द दुरोदरच्छ दुरोदरच्छद्मजितां समीहते नयेन जेतुं जगतीं सुयोधनः जेतुं जेतुं समीहते। समीहते समीहते नाम वाञ्छति वाञ्छ अथवा समीहते नाम प्रयत्नं करोति व्याप्रियते प्रयत्नं करोति। कः समीहते सुयोधनः समीहते किं कर्तुं समीहते जेतुं जेतुं समीहते केन जेतुं नयेन जेतुं कां जेतुं जगतीं जेतुं कथं भूतां जगतीं कथं भूतां जगतीं दुरोद दुरोदरच्छद्मजिताम् कथं भूतः सन् वनाधिवासिनः विशङ्कमानः। विशङ्कमानः कं विशङ्कमानः कं विशङ्कमानः पराभवम् तस्मात् तस्मात् नृपासनस्थः तस्मात् नृपासनस्थानतः पञ्चमीः वनाधिवासिनः भवतः वनाधिवासिनः कथं भूतः सन्नपि कथं भूतसन्नपि नृपासनस्थः अपि तर्हि सुयोधनः नृपासनस्थः अपि सुयोधनः नृपासनस्थः अपि वनाधिवासिनः भवतः पराभवं विशङ्कमानः सन् दुरोदरच्छद्मजितां जगतीं नयेन जेतुं समीहते। सुयोधनः नृपासनस्थः नृपासनस्थः अपि अपि वनाधिवासिनः भवतः पराभवं विशङ्कमानः सन् दुरोदरच्छद्मजितां जगतीं नयेन जेतुं समीहते हम्म। हम्म।
तर्हि तर्हि इदानीं आरब्धवान्, यदर्थं सः आगतवान् तद् वक्तुम् आरब्धवान्। तर्हि सः सुयोधनः नाम किं? दुर्योधनः, दुर्योधनस्य एव सुयोधनः नाम सुखेन युध्यते इति सुयोधनः। सः बहु लीलया युद्धं करोति। हम्म। सः नृपासनस्थोऽपि, इदानीं सः नृपासने अस्ति, नाम सः राजा अस्ति। नृपासनस्थः अपि वनाधिवासिनः भवतः पराभवं विशङ्कमानः। इदानीं भवन्तः सर्वे पाण्डवाः कुत्र सन्ति? वने सन्ति, अरण्यवासं कुर्वन्तः सन्ति। तर्हि हम्म। वने ये तिष्ठन्ति भवन्तः, भवतः अपि सः पराभवं विशङ्कमानः, पराभवस्य शङ्कां कुर्वन्, स्वीयपराभवस्य शङ्कया सः किं करोति? यां जगतीं, नाम जगती नाम राज्यं, यद् राज्यं तेन दुरोदरच्छद्मना जितम्। दुरोदरं नाम किं? द्यूतं, द्यूतं ज्ञायते खलु? सो हौ हम्म। इट् वास् द्यूतक्रीडा। द्यूतक्रीडा। तर्हि तत् छद्म, छद्म नाम कारणं, तद् मिषेण इति उच्यते। कीपिङ्ग् हम्म। दट् एस् बिकास् आफ् देर् डिफीट् इन् दट् द्यूतक्रीडा, आ, दुरोदर छद्मजिता। सो इट् वास् नाट् एक्चुअली वान् एस् इट् हेस् टु बि वान्। राज्यस्य जयं कथं स्यात्? युद्धेन स्यात्, हम्म। किन्तु तथा न जितम्। हम्म। किन्तु इदं राज्यं कथं जितं? दुरोदरच्छद्मना जितम्। अतः तर्हि किमागतम्? तत् नयेन समीहते, किं जेतुं समीहते पुस्तकत्य नाम। So it has, he did not actually mm, uh, acquire or uh, uh, got that Rajyam because of his valor, but because of some other reason which is not so valorous. Prido. ಹ್ಮ್. So he got it in a very wrong way, but he wants to instill, he wants to uh, uh, possess it with good deeds. नयेन जेतुं समीहते, नीत्या परिपालनेन, नाम नयेन नाम नीत्या वशीकर्तुं सः व्यापारं करोति. So even though he earned it in the wrong way, he is trying to protect it with the right way. Protect in the sense, keep it with himself. Because you can come and actually again take it from him. So he is very much frightened inside. So therefore, the way that he earned the Rajyam is very wrong, but he is trying to uphold that Rajyam with the positive deeds. जेतुं न प्रोटेक्ट Jetum Nayena Jetu Nama Vashīkartum. So to keep it in his Vasha, in his कंट्रोल. possession, control. Inheriting is different and protecting, possessing it is different, right? You may inherit 1,000 crores, but if you don't have the right kind of ability, you may just lose it within a day. ஜி ஃபர்ஸ்ட் லைனோட மீனிங் சரியா புரியல ஜி. பராபவம். Now though he was the king, Vanadivasanaha bhavataha parabhavam vishankamaanaha. So he is still having this doubt that he may get defeated by you who are in the forest. पराभवं Parabhavaha nama defeat. डिफीट. ओके. भवत् विशङ्कमानः अकारान्त पुंलिङ्ग विशङ्कमान शब्दस्य प्रथमाविभक्ति एकवचनान्तं रूपं भवतः तकारान्त पुंलिङ्ग भवत् शब्दस्य पंचमी विभक्ति एकवचनान्तं रूपं पराभवम् अकारान्त नपुंसकलिंग परा अकारान्त पुंलिंग पराभव शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं नृपासनस्थः अकारान्त पुंलिंग नृपासनस्थ शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपम् अपि अव्ययपदं वनाधिवासिनः नकारान्त पुंलिंग वनाधिवासिन् शब्दस्य पंचमी विभक्ति एकवचनान्तं रूपं
Hmm. दुरो दुरो दुरोदरच्छद्मजिताम् आ, Hmm. आकारान्त स्त्रीलिंग दुरोदरच्छद्मजिता शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं Hmm. समीहते Hmm. ईह ईह धातुः ईह धातोः सम् सम् इत्युपसर्गपूर्वक ईह धातोः सम् इत्युपसर्गपूर्वक ईह धातोः आत्मनेपदे अ, हम्म, लटि प्रथमपुरुषे एकवचनान्तं रूपं नयेन नयः अकारान्त पुंलिंग नयशब्दस्य तृतीया विभक्ति एकवचनान्तं रूपं जेतुं तुमुनन्त अव्ययम् जगतीम् ईकारान्त स्त्रीलिंग जगती शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं सुयोधनः अकारान्त पुंलिंग सुयोधन शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपम् recite this sloka विशङ्कमानो भवतः पराभवं नृपासनस्थोऽपि वनाधिवासिनः दुरोदरच्छद्मजितां समीहते न येन जेतुं जगतीं सुयोधनः